हरि ओम मान्ध्योः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि यतो यतः शमीहसि तदुन्नो अभयं कुरु षण्णः कुरु प्रजाभ्यो भयन्नः पशुभ्यः विश्वानि देव सवितर्दुरितानि पराशुभ जद्भद्रं तन्न आशुभ हरिः ओम ओम शान्तिः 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 सुशान्तिर्भवतु सर्वारिष्ट शान्तिर्भवतु ऐमारम्भः शुभाय भवतु ओम स्वस्ति श्रवण महागणाधिपतये नमः ओम श्री लक्ष्मी नारायणाभ्यां नमः।